इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। राष्ट्रपतिः द्रौपदी मुर्मुवर्या भारतीय अर्थव्यवस्थाम् अधिकम् आत्मनिर्भरीकर्तुं निर्याते उत्कृष्टतायाः आपादनस्य आवश्यकता सबलं प्रत्यपादयत्। नागरिकाश्च भारतं वैश्विक व्यापारस्य ज्ञानस्य च केन्द्रं विधातुम् अध्यर्थितवती। श्रमजीविका मन्त्री डॉ मनसुख माण्डविया प्रोक्तवान् यत् आजीविकायाः वृत्तेरवसराणां च उत्पादनं सुदृढ आत्मनिर्भर भारतस्य वर्तेते प्रमुखस्तम्भौ। नेपाले सोशल मीडिया इति सामाजिक सञ्जालेषु प्रतिबन्धं विरुध्य प्रदर्शनावसरे प्रदर्शनकारिणाम् आरक्षिबलानां च मध्ये संघर्षः। 14 जनाः मृताः, शताधिकाश्च व्रणिताः। अपि च भारतीय ऋतुविज्ञान विभागेन अद्य गुजराते, सौराष्ट्रे, राजस्थाने, सिक्किमे, कच्छे च पृथक् पृथक् स्थानेषु प्रचण्ड वृष्टेः अनुमानम् अस्ति कृतम्। अथ वार्ताः विस्तरेण। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य भारतीय अर्थव्यवस्थाम् अतोऽपि अधिकम् आत्मनिर्भरं कर्तुं निर्याते उत्कृष्टता आपादनस्य आवश्यकतायां बलं प्रदत्तवती। राष्ट्रपतिः नागरिकान् अध्यर्थितवती यत् भारतं ज्ञानव्यापारयोः एकं प्रमुख केन्द्रं विधातुं सविशेषं प्रयत्नशीलाः भवेयुः। राष्ट्रपतिः एतत् सर्वं नवदिल्ल्याम् आभियान्त्रिक निर्यात संवर्धन परिषदः रजत जयन्ति समारोहं सम्बोधयन्ती प्रावोचत्। असौ उक्तवती यत् कोविड काले आत्मनिर्भर भारतस्य आधारः सुतरां प्रतिष्ठापितः। एषा अग्रे अवदत् यत् आत्मनिर्भर भारतस्य एकः प्रमुखः आयामः एतदपि भवेत् यत् वैश्विक अस्थिरतायाः राष्ट्रिय अर्थव्यवस्थायां न्यूनान्न्यूनः प्रभावः स्यात्। श्रूयताम् तावत्। कोविड महामारी के दौरान आत्मनिर्भर भारत अभियान शुरू किया गया। कोविड महामारी से उत्पन्न हर प्रकार की चुनौतियों का सामना करके भारत ने जिस आत्मविश्वास का परिचय दिया और राष्ट्रीय क्षमता को बढ़ाकर वैश्विक चुनौतियों का सामना करने का एक प्रेरक उदाहरण है। राष्ट्रपतिः प्रावोचत् यत् अस्माकं देशे उपलब्धानाम् असाधारण क्षमतानाम् उपयोगेन वैश्विक व्यापारस्य समस्याः अवसरत्वेन परिवर्तनीयाः सन्ति। अनया एतद् विषये अपि प्रकाशः निक्षिप्तः यत् विश्व व्यापार व्यवस्थायाम् अन्ताराष्ट्रिय आर्थिक व्यवस्थायां च परिवर्तनस्य कारणेन EEPC संस्थानस्य भूमिका अतोऽपि महत्वपूर्णा जातास्ति। राष्ट्रपतिः प्रोक्तवती यत् EEPC अन्ताराष्ट्रिय आपणस्य भारतीयोत्पादकानां च मध्ये सेतुत्वेन कार्यम् आचरति। श्रूयताम् तावत्। EEPC अंतर्राष्ट्रीय बाजार और भारतीय उत्पादकों के बीच में सेतु का कार्य करता है। आपको ग्लोबल वैल्यू चेन में भारत की भूमिका को तथा भारत के उद्यमियों की भूमिका को निरंतर विस्तार देना है। वर्ल्ड ट्रेड ऑर्डर और इंटरनेशनल इकोनॉमिक ऑर्डर में हो रही परिवर्तनों में उनका कारण आपकी भूमिका और अधिक महत्वपूर्ण हो गई है। केन्द्रीय मन्त्री डॉ मनसुख माण्डविया अद्य उल्लेखितवान् यत् जैविकोत्पादनं वृत्तेरवसराणां परिकल्पनं च सुदृढ आत्मनिर्भर भारतस्य प्रमुखस्तम्भौ स्तः। असौ श्रमजीविका मन्त्रालयस्य एकस्य शासनेतर समवायस्य च मध्ये नवदिल्ल्यां युवजनेभ्यः जीविका प्रदानं कौशल विकासं च वर्धयितुम् एकस्मिन् साहमत्य ज्ञापन पत्रके हस्ताक्षर विधानावसरे सम्भाषते स्म। डॉ माण्डविया उक्तवान् यत् शासनेतर मञ्चैः साकं सहयोगेन जीविकानाम् अवसराः नूनमेव वर्धिष्यन्ते। कृषि सेवा आधारिक संरचना सन्निभानि महत्वपूर्ण क्षेत्राणि सुदृढानि भविष्यन्ति। अस्मिन् प्रसंगे अमुना अग्रे प्रोक्तं यत् राष्ट्रिय करियर सेवा पोर्टल एकां महत्वपूर्ण भूमिकां निर्वहति, यत्र 51 लक्षतोऽधिकानि पञ्जीकरणानि 46 लक्षमिताश्च रिक्तयः सूचीबद्धाः सन्ति, यत्र 8,000 मिताः अन्ताराष्ट्रियाः वृत्तयश्चापि समाविष्टाः सन्ति। श्रूयताम् तावत्। नेशनल कैरियर सर्विस पोर्टल पर 46 लाख वैकेंसी दर्शाई गई है और इंटरनेशनल जॉब अपॉर्चुनिटी के लिए भी नेशनल कैरियर सर्विस पोर्टल ने ई माइग्रेंट पोर्टल के साथ इंटीग्रेशन करा है और उसके द्वारा 28 वैकेंसीज ऑलरेडी नेशनल कैरियर सर्विस पोर्टल पर फ्लैग हो रही है।
संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र चापि श्रुतिगम्यो भविष्यति। नेपाले सामाजिक सञ्जाल प्रतिषेधस्य सर्वकारस्य निर्णयं विरुध्य युवजनैः प्रवर्तिते विरोध प्रदर्शने न्यूनान्यूनाः 14 जनाः मृताः, शताधिकाश्च व्रणिताः सूच्यन्ते। काठमाण्डु नगरस्य बानेश्वर क्षेत्रे अद्य जेनेरेशन जेड इति आधुनिक पीठिकायाः युवकानां प्रदर्शनस्य हिंस्ररूपे परिवर्तन कारणेन आरक्षिभिः विहिते गोलिका प्रहारे 14 जनाः मृताः सन्ति। प्रारम्भिक विवरण सूचनाभिज्ञायते यत् मृतकेषु 5 जनाः ट्रॉमा सेंटर मध्ये, अन्ये च सिविल चिकित्सालये मृताः। कतिपय पीडितानाम् अभिज्ञानस्य पुष्टिः नैव जातास्ति। शताधिकाः व्रणिताः जनाः चिकित्सालयेषु उपचाराधीनाः सन्ति। नेपाले सोशल मीडिया इति सामाजिक सञ्जाले प्रतिबन्ध प्रवर्तनात् आधुनिक युवानः मार्गेषु विरोध प्रदर्शनार्थं प्रेरिताः जाताः सन्ति। प्रारम्भे शान्तिपूर्णरीत्या विहितानि प्रदर्शनानि प्रदर्शनकारिणां संघीय संसत् परिसरे प्रवेशनानन्तरम् आरक्षिबलेन साकं संघर्षाचरणेन च हिंस्राचरणे परिवर्तितानि। तदनन्तरं काठमाण्डु प्रशासनेन काठमाण्डु नगरस्य बानेश्वर क्षेत्रे सञ्चाररोधादेशः प्रवर्तितः अस्ति। सामाजिक सञ्जालेषु प्रतिबन्धः गुरुवासरे तान् सामाजिक सञ्जालीय मञ्चान् लक्ष्यीकृत्य प्रवर्तितः, यैः सामाजिक सञ्जालीय मञ्चैः नेपाल सर्वकारेण साकं पञ्जीकरणं नैव कृतमासीत्। नेपाल सर्वकारस्य प्रबल कथनमस्ति यत् भूरिवारं सञ्चेतना प्रदानस्य अनन्तरम् अपि सामाजिक सञ्जालीय मञ्चैः स्थानीय अधिकारिभिः साकं पञ्जीकरणं नैव विहितम्। अत एव एषः प्रतिबन्धः प्रवर्तितः। अथ च एतत् पञ्जीकरणं सामग्रीणां विनिमये, अन्तर्जालीय माध्यमेषु अभद्र भाषा प्रयोगे, मिथ्या सूचना प्रसारे च अंकुशार्थं एतेषां सामाजिक सञ्जालीय मञ्चानाम् उत्तरदायित्वं सुनिश्चेतुम् एकः आवश्यकः पदक्षेपः अस्ति। सर्वकारस्य एषः पदक्षेपः शीर्षन्यायालयस्य तस्मिन् निर्देशे आधारितः अस्ति यस्मिन् लाइसेंस इति अनुमति पत्रकं विना सञ्चाल्यमानानां सामाजिक सञ्जालीय मञ्चानां नियमनस्य आह्वानं कृतमासीत्। अत्रान्तरे नेपालस्य प्रधानमन्त्रिणा केपी शर्मा ओली वर्येण अद्य सायं काठमाण्डु स्थिते आवासे मन्त्रिपरिषदः राष्ट्रिय सुरक्षा परिषदश्च आपातकालिकम् उपवेशनम् आकारितमस्ति। उपराष्ट्रपतिपदस्य कृते निर्वाचनं श्वः भविष्यति। एतस्मिन् निर्वाचने एनडीए संयुतेः प्रत्याशी महाराष्ट्रस्य राज्यपालः सीपी राधाकृष्णन् वर्यः एनडी संयुतेः प्रत्याशिनं सर्वोच्च न्यायालयस्य च प्राक्तनं न्यायाधीशं बी सुदर्शन रेड्डी वर्यं सम्मुखीकरिष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी श्वः त्वयप्लव दुष्प्रभावितस्य पञ्जाबस्य वर्तमानस्थितिं निरीक्षितुं गच्छति। एषः तत्रः समीक्षोपवेशनम् अपि आयोक्ष्यति इति सम्भाव्यते। भारतीय ऋतुविज्ञान विभागेन अद्य उत्तर गुजराते, सौराष्ट्रे, राजस्थाने, सिक्किमे, कच्छे च पृथक् पृथक् स्थानेषु प्रचण्ड वृष्टेः अनुमानम् अस्ति कृतम्। हिमाचल प्रदेशस्य केषुचित् भागेषु साम्प्रतमपि वृष्टिः निरन्तरं प्रचलति। यद्यपि राज्यस्य अनेकेषु क्षेत्रेषु प्रचण्ड वृष्टिः न्यूनीभूता वर्तते। अत्रान्तरे प्रशासनेन साहाय्योद्धार कार्याणि युद्धस्तरे तीव्रीकृतानि सन्ति। उत्तर गुजरातस्य अनेकेषु भागेषु वृष्टेः तीव्रता न्यूनीभूतास्ति। ध्येयमस्ति यत् तत्र ह्यः प्रचण्ड वृष्टिः जाता आसीत्, येन अद्यापि बहूनि क्षेत्राणि जलमग्नानि एव तिष्ठन्ति, अथ च अस्य प्रदेशस्य सामान्य जनजीवनं बाधितमस्ति। भाजपादलस्य एनडीए संयुतेश्च सांसदानां द्विदिवसीय कार्यशाला वर्तमाने नवदिल्ल्याः संसद परिसरस्य बालयोगी सभागारे प्रचलति। एषा कार्यशाला ह्यः प्रारब्धा आसीत्। प्रधानमन्त्री नरेन्द्र मोदी कार्यशालायाम् उपस्थितः अस्ति। भाजपा संसदीय दलेन प्रस्तावपूर्वकं विनिमातृभ्यः, व्यापारिजनेभ्यः, उपभोक्तृभ्यश्च जीएसटी परिमितेः अर्पीकरणस्य लाभप्रापणार्थम् आह्वानं कृतमस्ति। प्रधानमन्त्री मोदी कार्यशालायाः समापन सत्रमपि सम्बोधयिष्यति।